श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। श्रीमद्भागवते प्रथमस्कन्धे अष्टादशोऽध्यायः। सूत उवाच यो वै द्रौण्यस्त्रविप्लुष्टो न मातुरुदरे मृतः अनुग्रहात् भगवतः कृष्णस्याद्भुतकर्मणः। यो वै द्रौण्यस्त्रविप्लुष्टो न मातुरुदरे मृतः अनुग्रहात् भगवतः कृष्णस्याद्भुतकर्मणः। ब्रह्मकोपोत्थितात् यस्तु तक्षकात् प्राणविप्लवात् न सम्मुमोहोरुभयात् भगवत्यर्पिताशयः। उत्सृज्य सर्वतः सङ्गं विज्ञाताजितसंस्थितिः वैयासकेर्जहौ शिष्यः गङ्गायां स्वं कळेवरं। नोत्तमश्लोकवार्तानां जुषतां तत्कथामृतं स्यात् सम्भ्रमोऽन्धकालेऽपि स्मरतां तत्पदाम्बुजं। तावत् कलिर्न प्रभवेत् प्रविष्टोऽपीह सर्वतः यावदीशो महानुर्व्याम् आभिमन्यव एकराट्। यस्मिन्नहनियर्ह्येव भगवान् उत्ससर्जगां तदैवेहानुवृत्तोऽसौ अधर्मप्रभवः कलिः। नानुद्वेष्टि कलिं सम्राट् सारङ्ग इव सारभुक्। कुशलान्याशु सिद्ध्यन्ति नेतराणि कृतानि यत्। किं नु बालेषु शूरेण कलिना धीरभीरुणा अप्रमत्तः प्रमत्तेषु यो वृकोनृषु वर्तते। उपवर्णितम् एतद्वः पुण्यं पारीक्षितं मया वासुदेवकथोपेतम् आख्यानं यदपृच्छत। याः कथा भगवतः कथनीयोरुकर्मणः गुणकर्माश्रया पुंभिः संसेव्यास्ता बुभूषुभिः। ऋषयवूचुः सूतजीवसमा सौम्य शाश्वतीर्विशदं यशः। यस्त्वं शंससि कृष्णस्य मर्त्यानाम् अमृतं हिनः। कर्मण्यस्मिन्ननाश्वासे धूमधूम्रात्मनां भवान् आपाययति गोविन्द पादपद्मासवं मधु। तुलयामलवेनापि न स्वर्गं न पुनर्भवं भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः। को नाम तृप्येत् रसवित्कथायां महत्तमैकान्तपरायणस्य। नान्दं गुणानाम् अगुणस्य जग्मुः योगेश्वरा ये भवपाद्ममुख्याः। तन्नो भवान् वै भगवत्प्रधानः महत्तमैकान्तपरायणस्य। हरेरुदारं चरितं विशुद्धं शुश्रूषतां नो वितनोतु विद्वन्। स वै महाभागवतः परीक्षित येनापवर्गाख्यमदभ्रबुद्धिः। ज्ञानेन वैयासकिशब्दितेन भेजे खगेन्द्रध्वजपादमूलं। तन्नः परं पुण्यमसंवृतार्थम् आख्यानम् अत्यद्भुतयोगनिष्ठम्। आख्याहि अनन्दाचरितोपपन्नं पारीक्षितं भागवताभिरामम्। सूत उवाच अहो वयं जन्मभृतोऽद्यः स्म वृद्धानुवृत्त्यापि विलोमजाताः। दौष्कुल्यम् आधिं विधुनोति शीघ्रं महत्तमानामभिधानयोगः। कुतः पुनर्गृणतो नाम तस्य महत्तमैकान्तपरायणस्य। योऽनन्दशक्तिर्भगवाननन्तो महद्गुणत्वात् यमनन्दमाहुः। एतावतालं ननु सूचितेन गुणैरसाम्यानतिशायनस्य। हित्वेतरान् प्रार्थयतो विभूतिः यस्याङ्घ्रिरेणुं जुषतेन भीप्सोः। अथापि यत्पादनखावसृष्टं जगद्विरिञ्चोपहृतार्हणाम्भः। शेषं पुनात्यन्यतमो मुकुन्दात् को नाम लोके भगवत्पदार्थः। यत्रानुरक्ता सहसैव धीराः
व्यपोह्य देहादिषु सङ्गमूढं व्रजन्ति तत्पारमहंस्यमन्द्यं यस्मिन्नहिंसोपशमः स्वधर्मः अहं हि पृष्टोर्यमणो भवद्भिः आचक्ष आत्मावगमोऽत्र यावान् नभः पदन्त्यात्मसमं पदत्रिणः तथा समं विष्णुगतिं विपश्चितः एकदा धनुरुद्यम्य विचरन् मृगयां वने मृगान् अनुगतः श्रान्तः क्षुतितस्त्रिषितो भृशं जलाशयमचक्षाणः प्रविवेश तमाश्रमं ददर्श मुनिमासीनं शान्तं मीलितलोचनं प्रतिरुद्धेन्द्रियप्राण मनोबुद्धिम् उपारतं स्थानत्रयात् परं प्राप्तं ब्रह्मभूतम् अविक्रियं विप्रकीर्णजडाच्छन्नं रौरवेणाजिनेन च विशुष्यत्तालुरुदकं तदा भूतम् अयाचत अलब्धतृणभूम्यादिरसम्प्राप्तार्घ्यसूनृतः अवज्ञातम् इवात्मानं मन्यमानश्चुकोपः अभूतपूर्वः सहसा क्षुत्रिभ्याम् अर्दितात्मनः ब्राह्मणं प्रत्यभूत् ब्रह्मन् मत्सरो मन्युरेव च स तु ब्रह्मर्षेरंसे गतासुम् उरगं रुषा विनिर्गच्छन् धनुष्कोट्या निधाय पुरमागमत् एष किं निभृताशेषकरणो मीलितेक्षणः मृषा समाधिराहोस्वित् किं नु स्यात् क्षत्रबन्धुभिः तस्य पुत्रो अतितेजस्वी विहरन् बालकोर्भकैः राज्ञाघं प्रापितं तातं श्रुत्वा तत्रेदमब्रवीत् अहो अधर्मः पालानां पीव्नां बलिभुजाम् इव स्वामिन्यघं यद्दासानां द्वारपानां शुनाम् इव ब्राह्मणैः क्षत्रबन्धुर्हि द्वारपालो निरूपितः स कथं तद्गृहे द्वास्थः स भाण्डं भोक्तुम् अर्हति कृष्णे गते भगवति शास्त्रयुत्पथगामिनां तद्भिन्नसेतून् अद्याहं शास्मि पश्यत मे बलम् इत्युक्त्वा रोषताम्राक्षः वयस्यान् ऋषिबालकः कौशिक्याप उपस्पृश्य वाग्वज्रं विससर्जः इति लङ्घितमर्यादं तक्षकः सप्तमेहनी दंक्ष्यति स्म कुलाङ्गारं चोदितो मे ततद्रुहं ततो अभ्येत्याश्रमं बालः गले सर्पकलेवरं पितरं वीक्ष्य दुःखार्तः मुक्तकण्ठोरुरोधः स वा आङ्गिरसो ब्रह्मन् श्रुत्वा सुतविलापनम् उन्मील्य शनकैर्नेत्रे दृष्ट्वा स्वांसे मृतोरगं विसृज्य पुत्रं पप्रच्छ वत्स कस्माद्धिरोदिषि केन वा ते अपकृतम् इत्युक्तः स न्यवेदयत् निशम्य शप्तम् अतदर्हं नरेन्द्रं स ब्राह्मणो नात्मजम् अभ्यनन्दत् अहो बतांहो महदज्ञते कृतम् अल्पीयसि द्रोह उरुर्दमोधृतः न वै नृभिर्नरदेवं पराख्यं सम्मादुमर्हस्य विपक्वबुद्धे यत्तेजसा दुर्विषहेण गुप्ता विन्दन्ति भद्राण्यकुतो भयाः प्रजाः अलक्ष्यमाणे नरदेवनाम्नि रथाङ्गपाणा वयम् अङ्गलोकः तदा हि चौर्यप्रचुरो विनङ्क्ष्यति अरक्ष्यमाणो अविवरूथवत्क्षणात् तदद्य नः पापम् उपैत्यनन्वयं यन्नष्टनाथस्य वसोर्विलुम्पकात् परस्परं घ्नन्ति शपन्ति वृञ्जते पशून् स्त्रियोर्थान् पुरुदस्य वो जनाः तदार्यधर्मश्च विलीयते नृणां वर्णाश्रमाचारयुतस्त्रयीमयः तदोर्थकामाभिनिवेशितात्मनां शूनां कपीनाम् इव वर्णसङ्करः धर्मपालो नरपतिः स तु सम्राट् बृहच्छ्रवाः साक्षान् महाभागवतो राजर्षिर्हयमेधयाट् क्षुत्रिश्रमयुतो दीनः नैवास्मच्छापमर्हति अपापेषु स्वभृत्येषु बालेनापक्वबुद्धिना
पापं कृतं तद्भगवान् सर्वात्मा क्षन्तुमर्हति तिरस्कृता विप्रलब्धाः शब्दाः क्षिप्ताः ता अपि नास्य तत् प्रतिकुर्वन्ति तद्भक्ताः प्रभवोऽपि हि इति पुत्रकृताघेन सोऽनुतप्तो महामुनिः स्वयं विप्रकृतो राज्ञा नैवाखं तद् अचिन्तयत् प्रायशः साधवो लोके परैर्द्वन्द्वेषु योजिताः न व्यथन्ति न हृष्यन्ति यत आत्मा गुणाश्रयः प्रायशः साधवो लोके परैर्द्वन्द्वेषु योजिताः न व्यथन्ति न हृष्यन्ति यत आत्मा गुणाश्रयः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे विप्रशापोपलम्भनं नाम अष्टादशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।